श्रीमन्नारायणीयम् एकादशं दशकम् सनकादीनां वैकुण्ठप्रवेशवर्णनं जय विजय शापवर्णनं हिरण्यकशिपु हिरण्याक्षोत्पत्तिवर्णनं च क्रमेण सर्गे परिवर्धमाने कदापि दिव्यासनकातयस्ते भवद्विलोकाय विकुण्ठलोकं प्रपेदिरे मारुतमन्दिरेश मनोजनैः श्रेयसः काननाद्यैः अनेकवापी मणिमन्दिरैश्च अनोपमन्दं भवतो निकेतं मुनीश्वराः प्रापुरतीतकक्ष्याः भवद्दिदृक्षून् भवनौ विविक्षून् द्वास्थौ जयस्तान् विजयोऽप्यरुन्धाम् तेषाञ्च चित्ते पदमापकोपः सर्वं भवत्प्रेरणयैव भूमन् वैकुण्ठलोकानुचितप्रचेष्टौ कष्टौ युवान् दैत्यगतिं भजेतम् इति प्रशप्तौ भवताश्रयौ तौ हरिस्मृतिर्नोऽस्त्विदिने मतुस्तान् तदेतदाज्ञाय भवानवाप्तः सहैव लक्ष्म्या बहिरम्बुजाक्ष खगेश्वरां सापितचारुबाहुः आनन्दयं स्थानभिराममूर्त्या प्रसाद्य गर्भिस्तुवतो मुनीन्द्रान् अनन्यनाथावथ पार्षदौ तौ सम्भ्रम्भयोगेन भवैस्त्रिभिर्मामुपेतमित्यातकृपण्यगादीः त्वदीयभृत्या वधकाश्यपातौ सुरारिवीरा उदितौ दितौ द्वौ सन्ध्यासमुत्पादनकष्टचेष्टौ यमौ च लोकस्य यमाविवान्यौ हिरण्यपूर्वः कशिपुः किलैकः परो हिरण्याक्ष इति प्रतीतः उभौ भवन्नाथमशेषलोकं रुषाण्यरुन्धान् निजवासनान्थौ तयोर्हिरण्याक्षमहासुरेन्द्रः रणाय धावन्ननवाप्तवैरी भवत्प्रियाङ्क्ष्मां सलिले निमज्य चचारगर्वाद्विनदन् गदावान् ततो जलेशात् सदृशं भवन्तं निशम्य बभ्राम गवेशयं स्वां भक्तैः दृश्यः स कृपानिधे त्वं निरुन्धिरोगान् मरुदालयेश नारायणाखिलगुरो भगवन्नमस्ते नारायणाखिलगुरो भगवन्नमस्ते।